सर्वेपि मान्यवराः यदा सभागृहम् आयान्ति तदा सम्प्रार्थना इयं वर्तते यत् सर्वेपि उत्थाय स्वामिनां स्वागतं कुर्वन्तु इति। अचिरात् सर्वेषां मान्यवराणाम् आगमनं भविष्यति। सर्वेपि छात्राः अन्ये च सूच्यन्ते सभागृहम् आगत्य स्थानम् अलङ्कुर्वन्तु इति। मान्यवराः सम्प्राप्ताः वर्तन्ते, सर्वेपि प्रार्थ्यन्ते उत्थाय सर्वेषां मान्यवराणां स्वागतं कुर्वन्तु इति। परमपूजनीयाः गोविन्ददेवगिरि आचार्याः, अद्यतनकार्यक्रमस्य प्रमुखातिथयः रजनीशशुक्लमहोदयाः, एवं च शतावधानिनः आर्गणेशमहोदयाः, कुलगुरवः वर्खेडिमहोदयाः सम्प्रार्थ्यन्ते मञ्चमलङ्कृत्य अस्मान् उपकुर्वन्तु इति। उद्घाट्य योगकलया हृदयाब्जकोशं धन्यैश्चिरादपि यथारुचि गृह्यमाणः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयस्समे दिशतु शाश्वतिकं मुकुन्दः। नमस्सभायै साध्यक्षायै। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालय पक्षतः वर्णेकर महोदयानां प्रज्ञाभारती वर्णेकर महोदयानां जन्मशताब्दमहोत्सवनिमित्तं तथा च संस्कृतसप्ताह निमित्तेन अद्य अभिनवः कश्चन अष्टावधानस्य कार्यक्रमः आयोजितः वर्तते। कार्यक्रमे अस्मिन् उपस्थिताः सन्ति स्वदिव्यसान्निध्येन अस्मान् उपकर्तुम् अलङ्कृतवन्तः एते आचार्याः गोविन्ददेवगिरिमहाशयाः, अष्टावधानिनः आर् गणेशमहोदयाः, अन्ताराष्ट्रीयहिन्दीविश्वविद्यालयस्य कुलपतयः रजनीशशुक्लमहोदयाः प्रमुखातिथिरूपेण विराजन्ते। कार्यक्रमस्य अध्यक्षं वहन्ति अस्माकं विश्वविद्यालयस्य कुलगुरवः मान्याः आचार्याः वर्खेडिमहोदयाः। सर्वेपि मान्यवराः प्रार्थ्यन्ते भारतीयपरम्परामनुसृत्य वयं दीपप्रज्वलनपुरस्सरं कार्यक्रमस्य आरम्भं कुर्मः। सर्वेपि मान्यवराः प्रार्थ्यन्ते दीपप्रज्वलनं विधातुं। वैदिकमन्त्राः गायन्ति अस्मच्छात्राः। हरिः ओं चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च पराणश्च मुखादग्निरजायत आब्रह्मणं ब्राह्मणो ब्रह्मवर्चसि जायतामाराष्ट्रे राजन्यः शूर इकव्योद्व्याधिमहारथो जायतान्दोग्ध्रि धेनुर्बोढा नडवानाशुः सप्तेः पुरन्दर्जोघादृष्णो रथेष्ठाः सभेयो जुवास्य यजमानस्य वीरो जायतान्निकामे निकामेनः पर्जन्योर्बर्खतु फलवत्यो न योखदयः पच्यन्ताञ्जो वक्षेमो नः कल्पतां हरिः ओं। धन्यवादः। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः। काव्यशास्त्रविनोदेन कालो गच्छति धीमतां। तर्हि सर्वेपि वयं धीमतः अद्य साहित्यस्य सङ्गीतस्य कलायाश्च अभिनवम् अयं कार्यक्रमम् आस्वादयितुम् अत्र उपस्थिताः। कार्यक्रमस्य वैदिकमन्त्रैः आरम्भः समभवत्। सम्प्रति लौकिकमङ्गलाचरणं विधातुम् अहम् अस्माकं छात्रां प्राचीभट्टाम् अत्र आह्वये। वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं
वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं रसिकहृदय वीणा झङ्कारकारिणीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं सुकविसुकृति यशोधवल वसनशालिनीं ऋषिमुनिगण पुण्यवचन रत्नमालिनीं नवरसमय भुवन महाशिल्पकल्पिनीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं धन्यवादः। गतवर्षद्वयात् अस्माकं कुलगुरूणां मनसि दृढा इच्छा आसीत् यत् नागपुरस्थसामाजिकानां कृते विश्वविद्यालयस्य संस्कृतछात्राणां कृते च अष्टावधानम् इत्यस्याः कलायाः परिचयः अवश्यं भवेदिति। दाक्षिणात्यप्रदेशेषु सुप्रसिद्धा इयम् अष्टावधानस्य कला अत्रापि सुपरिचिता भवतु, अस्मच्छात्राः अपि तादृश उपक्रमे प्रेरिताः भवन्तु इति संकल्पना मनसि निधाय संस्कृतसप्ताह उत्सवस्य प्रसङ्गः आसीत्। पुनश्च सौभाग्यवशात् प्रज्ञाभारती वर्णेकर महोदयानां जन्मशताब्दोत्सवः अपि प्रचलति। तद् प्रसङ्गं वयं साधितवन्तः। तेन निमित्तेन अस्माकं विश्वविद्यालयस्य संस्कृतभाषा तथा साहित्यविभागः, अस्माकं विश्वविद्यालयस्य पूर्वछात्रसङ्घटना सन्निधिः इति, एवं च वर्णेकर शताब्दी महोत्सव समितिः एतेषां समन्वयेन अयं कार्यक्रमः आयोजितः वर्तते। कार्यक्रमे अस्मिन् उपस्थितानां मान्यवराणाम् इयं सत्कारस्य वेला। तत्रादौ परमपूजनीयाः मान्याः गोविन्ददेवगिरि महोदयाः स्वसान्निध्येन अस्मान् उपकुर्वन्ति। तेषां सत्कारं सम्मानं च विधातुम् अस्माकमेव सौभाग्यम्। अहं कुलगुरुमहोदयान् सम्प्रार्थये पूजनीयानां परमश्रद्धेयानां गोविन्दगिरिमहोदयानां विश्वविद्यालयपक्षतः सम्माननं कुर्वन्तु इति। धन्यवादः। कार्यक्रमे अस्मिन् प्रमुख अतिथिरूपेण उपस्थिताः सन्ति वर्धा स्थित अन्ताराष्ट्रीय हिंदी विश्वविद्यालयस्य कुलपतयः प्रोफेसर् रजनीश शुक्लमहोदयाः। इमे दार्शनिकाः, संस्कृतविद्वांसः, अन्ताराष्ट्रीयस्तरे सुविख्याताः। एतेषाम् आगमनेन अस्माभिः सन्तोषः नूनं प्राप्तः वर्तते। पुनश्च एकवारं कुलगुरूणां समीपे अहं सविनयं निवेदनं करोमि यत् उपस्थितानां प्रमुखातिथीनां रजनीशशुक्लमहोदयानां विश्वविद्यालयपक्षतः स्वागतं सम्माननं च कुर्वन्तु इति। धन्यवादः आचार्याः। अद्यस्य कार्यक्रमस्य निमित्तम् अत्र वयं समुपस्थिताः ते सन्ति शतावधानिनः आर् गणेश महोदयाः, विश्वविख्यातः, येषां परिचयपत्रं सर्वेषां करकमले वर्तते एव। अल्पैः शब्दैः अपि तेषां प्राशस्त्यं वक्तुम् अवश्यम्। इदमेव एकं चिह्नं लक्ष्मतैः प्रदर्शितं यत् विद्वान् विनयेन शोभते इति। अतः न अधिकं किमपि वच्मि,
अवधानी महोदयानां विश्वविद्यालयपक्षतः सम्माननं विधातुम् अहं सप्रश्रयं प्रार्थये अस्माकं विश्वविद्यालयस्य कुलगुरुमहोदयान् वर्खेडी आचार्यान्। विश्वविद्यालयपक्षतः अयम् अवसरः अस्माकं कृते सम्प्राप्तः वर्तते। एतेषां ज्ञानसाधकानां वस्तुतः प्रज्ञाभारती वर्णेकराणां शताब्दमहोत्सवः, तर्हि प्रज्ञाभारतेः प्रज्ञापुष्पेन एव इयं समर्चना वर्तते इति मे मतिः। तेषां सम्माननं कर्तुं सर्वेषां कृते प्रार्थना। धन्यवादः। कार्यक्रमस्य अस्य अध्यक्षं वहन्ति अस्माकं विश्वविद्यालयस्य कुलगुरवः आचार्यः श्रीनिवासवर्खेडी महोदयः। तेषां स्वागतं कर्तुम् अहं दर्शनविभागप्रमुखां डॉक्टर कलापिनी अगस्ती महोदयां सम्प्रार्थये। विश्वविद्यालयपक्षतः अस्य कार्यक्रमस्य पक्षतः तेषाम् अत्र कार्यक्रमे अस्मिन् स्वागतम्। कार्यक्रमे अस्मिन् उपस्थिताः सन्ति पृच्छकाः। अष्टावधानस्य कार्यक्रमः, 8 पृच्छकाः उपस्थिताः सन्ति। पश्चात् तेषामपि यथा अवसरं वयं स्वागतं सम्माननं च कुर्मः। सम्प्रति शब्दसुमनोभिः सर्वेषां पृच्छकानाम् अहं स्वागतं करोमि। एवमेव वर्णेकर शताब्दी महोत्सवनिमित्तेन अत्र उपस्थिताः सन्ति वर्णेकर परिवारसदस्याः। तेषामपि विश्वविद्यालयपक्षतः स्वागतं वच्मि। पूर्वछात्रसङ्घटनायाः सदस्याः, अस्माकं पूर्वछात्राः, साम्प्रतनछात्राः, विश्वविद्यालयस्य अधिकारिणः, अध्यापकाः, एवं च वार्ताहराः, सामाजिकाः, संस्कृतानुरागिणः, विशिष्य कार्यक्रमस्य अस्य आस्वादनाय विशेषत्वेन उपस्थिताः तत्तत् अधिष्ठानस्य प्रतिनिधयः, अनेकेषां महाविद्यालयानां प्रतिनिधयः अत्र उपस्थिताः सन्ति। रामकृष्णमठात् आचार्याः उपस्थिताः सन्ति, सङ्घपरिवारसदस्याः उपस्थिताः सन्ति, खेड्कर्जी महोदयाः, अरविन्दजोशी महोदयाः, एवम् एकैकशः नामानि स्वीकर्तुं नाल्पः समयः अपेक्षितः। तस्मात् उपस्थितानां सर्वेषामपि संस्कृतानुरागिणां शब्दसुमनोभिः स्वागतं व्याहृत्य सम्प्रति अहं गोविन्ददेवगिरि आचार्यान् सम्प्रार्थये आशीर्वचोभिः अस्मान् अनुगृह्णन्तु इति। वर्णानाम् अर्थसंघानां रसानां छन्दसामपि मंगलानां च कर्तारौ वन्दे वाणी विनायकौ। नमामि सद्गुरुं शान्तं सच्चिदानंद विग्रहं पूर्णब्रह्म परानंदम ईशम् आळंदीवल्लभं। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। माधुर्यरसकल्लोलां शिवशक्त्यैकरूपिणीम् अमृतानुभवार्थाय वन्दे ज्ञानेशनन्दिनीं। यस्य वेदमयी वाणी, यस्य देवमयी तनुः, यस्य ब्रह्ममयी दृष्टिः, स गुरुः पातु मां सदा। प्रज्ञाभारती श्रीवर्णेकर महोदयानां जन्मशताब्दी अवसरे आयोजितः अयं कार्यक्रमः शतावधानित्व प्रदर्शनस्य ममापि नूतन एव। मया कदापि ईदृशः कार्यक्रमः श्रुता तो आसीत्, न दृष्टः, किन्तु समयोऽयं भारतस्य सर्वासां विद्यानाम् उत्थानस्य, तेन अस्य राष्ट्रस्य उत्थाने यैः स्वीयं सम्पूर्णं जीवनं प्रदत्तं ईदृशानां स्वर्गतानां प्रज्ञाभारतीनां वर्णेकर महोदयानां जन्मशताब्दौ अस्य कार्यक्रमस्य आयोजनं निश्चितरूपेण परम औचित्यपूर्णम्। प्राचीने भारतीय वातावरणे अनेकाः विद्याः आसन्, या अधुना
लुप्तप्रायाः, किन्तु वयं सर्वे अनुगृहीताः दाक्षिणात्यानाम् एतेषां लोकानां यैः एतासां विद्यानां संरक्षणं कृतम्। अष्टावधानित्वं प्रज्ञायाः विकसनं विना न संभवति। अधुना मनोविज्ञानशास्त्रे वयं मल्टिपल इंटेलिजेंस इति श्रवणं कुर्मः। धियो यो न प्रचोदयात्, अस्मिन् मंत्रे धियः इति बहुवचनं। प्रज्ञायाः अनेकाः किरणाः, तेषां कथं विकसनं भवेत्, एषा सा विद्या। नूतनैः छात्रैः अपि ग्राह्या, ते तदर्थं सफला भवन्तु, प्रेरिताश्च सन्तु इति शुभकामनां दत्वा विरमामि। धन्यवादाः आचार्याः। सम्प्रति सर्वेषामपि मान्यवराणां पुरतः इयम् अभ्यर्थना वर्तते, ते अधः उपविश्य स्थानम् अलङ्कुर्वन्तु इति। सम्प्रति अष्टावधानस्य कार्यक्रमस्य आरम्भः भविष्यति। आचार्यः गोविन्ददेवगिरिमहोदयः, रजनीशशुक्लमहोदयः एवं च अध्यक्षाः कुलगुरुमहोदयाः प्रार्थ्यन्ते, ते स्थानम् अलङ्कृत्य कार्यक्रमस्य शोभां वर्धयन्तु। यस्य कार्यक्रमस्य निमित्तं वयमत्र सर्वेपि समागताः स्मः, तस्य कार्यक्रमस्य इयं वेला अष्टावधानस्य कार्यक्रमः। अत्र वस्तुतः शतावधानिनः एते आर् गणेश महोदयाः, किन्तु अस्माकं सामर्थ्याभावात् शतं पृच्छकानां व्यवस्थां कर्तुं वयम् असमर्थाः इति कृत्वा अष्टावधानम् अस्माभिः आयोजितं वर्तते। तर्हि ये अद्य कार्यक्रमस्य अस्य शोभां वर्धयन्ति ते मुख्याः सन्ति पृच्छकाः, तान् अहमत्र सम्प्रार्थये आगत्य मञ्चमलं कुर्वन्तु। बेङ्गलूरुतः समागतः शशिकिरणमहोदयाः, वासुकीमहोदयः, गणेशभट्टमहोदयः, रामकृष्णपेजत्तायमहोदयाः, पुनश्च अस्माकं विश्वविद्यालयस्य अधिष्ठाता डॉक्टर मधुसूदनपेन्नामहोदयः, अस्माकं ज्योतिषविभागाध्यक्षः डॉक्टर दिनकरमराठेमहोदयः, एवं च शिवरामभट्टमहोदयः, एवम् अस्माकं छात्रा प्राचीभट्ट, एते सर्वेपि पृच्छकत्वेन अत्र स्थानम् अलङ्कुर्वन्तु इति सम्प्रार्थये। प्राची भट्ट, डॉक्टर दिनकर मराठे, डॉक्टर शिवराम भट्ट, आचार्यः मधुसूदन पेन्ना महोदयः।
अस्मिन् कार्यक्रमे अष्टावधाननिमित्तं समुपस्थिताः सन्ति पृच्छकत्वेन 8 अवधानिनां साहाय्यार्थं तेषां परीक्षणार्थं पृच्छकत्वेन उपस्थिताः सन्ति एते 8 सदस्याः विश्वविद्यालयपक्षतः तेषाम् एकवारं वयं स्वागतं सन्माननं च कुर्मः। पश्चात् अहम् अवधानी महोदयान् सम्प्रार्थये, तदनन्तरं ते सूत्राणि स्वीकृत्य अग्रे कार्यक्रमं चालयन्तु। विश्वविद्यालयपक्षतः पृच्छकानां स्वागतं सम्माननं च विधातुम् अहम् अस्य विश्वविद्यालयस्य कुलगुरुमहोदयान् आचार्यान् श्रीनिवासवर्खेडी महोदयान्, अधिष्ठाता अस्माकं संस्कृतसङ्कायस्य डॉक्टर नन्दापुरी, अस्माकं मान्यः कुलसचिवः डॉक्टर CG विजयकुमार महोदयः, एवं च वर्णेकर शताब्दी महोत्सवपक्षतः श्रीनिवास वर्णेकर महोदयान् सम्प्रार्थये ते आगत्य एतेषां सर्वेषां पृच्छकानां विश्वविद्यालयपक्षतः शताब्दी महोत्सवपक्षतः स्वागतं कुर्वन्तु इति। अत्र बेङ्गलूरुतः एवं च कोच्चितः एवं विभिन्नप्रान्तेभ्यः समुपस्थिताः सन्ति पृच्छकाः। तत्रादौ अतिथीनां वयम् आदौ सम्माननम् अथवा स्वागतं कुर्मः। शशिकिरण महोदयाः, एतेषां विशिष्टपरिचयम् अनन्तरम् अष्टावधानी महोदयाः करिष्यन्ति। नाम्ना परिचयामि। शशिकिरण महोदयाः पृच्छकत्वेन वर्तते, तेषां स्वागतं सम्माननं च कर्तुम् अहं सम्प्रार्थे। तत्पश्चात् वासुकी महोदयः, तदनन्तरं गणेशभट्ट महोदयः, तत्रापि अवधानं स्यादिति आदेशः। अवधानकार्यक्रमः अयम्। अग्रे गणेशमहोदयः, तत्पश्चात् कोच्चितः समागतः अस्माकं सुहृद्वर्यः रामकृष्णपेजत्ताय महोदयः, चन्द्रगुप्तवर्णेकर महोदयः प्रार्थ्यन्ते। रामकृष्णपेजत्ताय महोदयानां स्वागतं सन्माननं च कर्तुम्। तत्पश्चात् अस्माकं विश्वविद्यालयस्य अधिष्ठाता दर्शनसङ्कायप्रमुखाः महाकवयः डॉक्टर मधुसूदन पेन्ना महोदयाः, ते अपि अद्य आशुकविता इति विषये पृच्छकत्वेन उपस्थिताः सन्ति। पेन्ना महोदयानामपि स्वागतं कर्तुम् अहं सम्प्रार्थये। मधुसूदन पेन्ना महोदयाः, एवं डॉक्टर दिनकर मराठे महोदयः संख्याबन्धः गणितीय प्रश्नानां कृते सः उपस्थितः वर्तते, संख्याबन्धम् उपस्थापयितुं। तत्पश्चात् निषेधाक्षरी इत्यस्मिन् विषये प्रश्नान् पृच्छति अस्माकं सुहृद्वर्यः व्याकरणरत्नम् इति बिरुदेन सम्मानितः डॉक्टर शिवरामभट्ट महोदयः। एवं च काव्यवाचनम् इति सन्दर्भे स्वकाव्यगायनेन अस्मान् अत्र पृच्छकत्वेन उपस्थिता वर्तते प्राचीभट्ट, अस्माकं पूर्वच्छात्रा, तथा सम्प्रति संस्कृतशिक्षिकारूपेण सा कार्यं करोति। सापि काव्यवाचनम् इत्यस्मिन् विषये एवं संख्याबन्धः इत्यत्र कोष्ठके लेखनसहायार्थं साहाय्यं करिष्यति अस्माकं छात्रा श्रीवरदा माळगे, तस्याः अपि स्वागतम् अहं करोमि। सर्वेषामपि धन्यवादाः अत्र आगत्य तैः सर्वेषां सम्माननं स्वागतं च कृतमिति निमित्तं। समयम् अधिकं न स्वीकृत्य अहं सम्प्रति सर्वेषाम् उपस्थितानां पृच्छकानाम् अवधानी महोदयानां च शब्दसमूहे पुनरेकवारं स्वागतं व्याहृत्य सम्प्रार्थये यत् अग्रिमसूत्रसञ्चालनं ते स्वीकुर्वन्तु। धन्यवादाः। ओम तत्सत्। ओम तत्सत्। सर्वेभ्यो नमः। श्रूयते खलु मम वाणी भवद्भ्यः?
आं श्रूयते इदानीं श्रूयते सर्वेभ्यो नमः शृण्वन्ति वा आह आं सन्तोषाय नितरां सौभाग्यास्पदं दिनमिदं नूनमहं कालिदासमहाकवेर्विश्वविद्यालयात् सभाजितोऽस्मि आहूतोऽस्मि तत्र प्रधानहेतुत्वेन विराजन्ते कुलगुरवः श्रीमन्तः विद्वत्तल्लजाः अक्षपादशास्त्रे विराजमानाः मूर्धन्यपण्डिताः अस्मद् वयस्यवर्याः वरखेडिवर्याः तथा च अन्ये ये विद्वांसाः वर्तन्ते आयोजकाः वर्तन्ते तेषां प्रणयेन कार्यमिदं व्यवस्थितं तस्मात् सर्वेभ्यः मम कृतज्ञतार्पणं कृतज्ञतां समर्पयामि तथा च मम अत्यन्तम् आराध्यकविपुङ्गवाः ये वर्णेकरमहोदयाः बहु कालादारभ्य तेषां प्रायेण सर्वाण्यपि काव्यानि मया नैकवारम् अवलोकितानि पठितानि आस्वादितानि तद्विषये व्याख्यानानि च प्रदत्तानि गतमासे एव आधुनिकसंस्कृतकवीनां विषये भाषमाणेन मया वर्णेकरमहोदयानां शिवराज्योदयं काव्यम् अधिकृत्यैव व्याख्यानं किञ्चित् प्रदत्तम् एवं तेषां दर्शनभाग्यं न मम जातं तदर्थं वञ्चितोऽस्मि इति नेत्रां दूये आत्मानम् एवं विद्यमाने तेषां शताब्द्युत्सवसन्दर्भे कार्यक्रमः अयम् अष्टावधानरूपेण आयोजितः इति मत्परतः अयमञ्जलिः इति मन्ये तथा च ये पृच्छकाः विविधप्रान्तेभ्यः समागताः तेभ्यः विद्वद्वरेभ्यः विदुष्यै च प्रणतिः समर्पयामि अवधानम् एका कला भवन्तः जानन्ति भवत्यश्च प्राचीना कला कविताप्रधानरूपेण विद्यमाना कला तत्र मम आभाणकरूपेण काचित् सूक्तिः पूर्वमेव रूपिता अवधानं कर्तुं कष्टम् आयोजयितुं कष्टतरं साक्षात्कर्तुम् अनुभवितुम् इतोपि कष्टतमम् इति तेभ्यः भवद्भ्यः मम सहानुभूतयः नितरां वर्तन्ते कस्मात् दुःखं काव्यम् इति कश्चन प्राकृतकविराः दुःखम्मि कव्वकम्म इति काव्यकर्मैव दुःखं श्रोतुम् इतोपि दुःखकरं भवति तस्मात् मन्ये यावत्पर्यन्तं शक्यं भवद्भिः स्थातुं तावत्पर्यन्तं सुखेन उपविशन्तु यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन उपविश आवाहितो भव अवगुण्ठितो भव इत्यादि आवाहनं वयं कुर्मः कर्मकाण्डे पूजादिकेषु तथैव सहृदयानाम् आवाहनं करिष्ये विसर्जनं तु न करिष्ये विधिनेव विसर्जनं सर्वं भूयात् न मया परन्तु सहानुभूतिभासुरैः भवद्भिः उपवेष्टव्यं नो चेत् आस्वादनं बहु कष्टकरं भवति आस्ताम् अलमतिविस्तरेण इति यथा संस्कृतनाटकेषु सूत्रधारः भणति तथैव पूर्वरङ्गाधिक्यं मास्त्विति साक्षात् अवधानस्य संक्षेपः परिचयः सर्वेभ्यः दत्त एव तस्मात् प्रार्थनापद्यपुरस्सरं वच्मि अवधाने आवर्तचतुष्टयं भवति 4 rounds will be there in every round 1 line each per round 1 line per round will be completed in this section दक्षिणतः ये उपविशन्ति रैटिस् तेभ्यः धारणपूर्वकं पादमेकं प्रदास्यामि वामतः ये उपविशन्ति तत्र धारणांशाः न भवन्ति किञ्च तत्र किञ्चिदिव आयोजनार्थं व्यत्यासः कृतः चित्रबन्धपृच्छकः तत्र वर्तते तस्यापि धारणपूर्वकं नाम स्मरणपूर्वकम् उत्तराणि दीयन्ते अत्र संख्याबन्धे ये विद्वांसाः विराजन्ते तेभ्यः संख्याः प्रदास्यामि तस्यापि धारणं भवति किञ्च काव्यवाचने आशुकवित्वे अप्रस्तुतप्रसङ्गे धारणादिकं ज्ञापकपूर्वकं पुनः कथनमिति न भवति परन्तु एतदवधेयम् एवं विद्यमाने अवधाने पद्याङ्गानि कानिचन भवन्ति समस्यापूर्णं दत्तपदी अथवा दत्तपदं निषेधाक्षरं तदनन्तरं चित्रकविता एवं चतुष्टयम् अङ्गचतुष्टयं धारणापूर्वकं भवति संख्याबन्धः चित्तविक्षेपाय भवति टु डिस्ट्राक्ट् दि मैण्ड् तदनन्तरम् अप्रस्तुतप्रसङ्गे तावत् जनरञ्जनार्थं चित्तैकाग्र्यभञ्जनार्थं च भवति अशक्तोऽहं गृहारम्भे शक्तोऽहं गृहभञ्जने इति भवति तदनन्तरं काव्यवाचनं तु अवधानिनः भावयित्री प्रतिभा विद्यते वा न वयं जानीमहे किञ्च भावयित्री प्रतिभा वर्तते वा न वा इति ज्ञातुं विज्ञातुं तत्र काव्यवाचनेन
पूर्वकवीनां काव्यानि आधृत्य तेषां व्याख्यानं कथं कुर्यादयम् अवधानी इति रसिकाः जानन्ति। तथा भवति। अप्रस्तुतप्रसङ्गः उक्तमेव, तस्य विवरणम्। आशुकवितायां निर्बन्धराहित्यं निर्निबन्धं कथमिव तस्य कविता प्रसरेत् इति ज्ञातुम् एवं रञ्जनीयांशाः बोधनीयांशाः तदनन्तरं रञ्जनबोधनयोजनभरिताः अंशाः एवं नैके भवन्ति। तत्र गृहकवित्वमिति न किञ्चिदपि भवति, केवलं प्रार्थनपद्यानि द्वित्रीणि भवन्ति। तद् अतिरिच्य सर्वाण्यपि पद्यानि तस्मिन्नेव क्षणे क्रियमाणानि भवन्ति। तदर्थम् अवधानार्थं पूर्वसिद्धता या कापि नापेक्षिता। पूर्वं केचन महान्तः विद्वांसः नैयायिकाः हरिदासभट्टमहोदयाः भणन्ति स्म, पूर्वसिद्धता नापेक्षिता किञ्च अपूर्वसिद्धता अपेक्षिता इति। अपूर्वसिद्धिः भवति वा न ज्ञायते। कस्मात् कविः करोति काव्यानि रसिको वेत्ति तद्रसम् इति। कदाचित् कविनापि न ज्ञायते रसः। పదపుష్టిం పరికించి శబ్దవిధులను పాటించి అప్తంబులం ఆర్తంబులం ఉదయం పంగలం ఇంతెగాని అది ఏదో తక్కువై తోచునా కొదువం తీర్చు కవిత్వ బీజమిది మాకుం చిక్కునో చిక్కుదో ఇది ప్రఖ్యాతః సంస్కృత కర్ణాటాంధ్ర సవ్యసాచిత్వేన విరాజమానాः రాళ్లపల్లి అనంతకృష్ణశర్మ మహోదయాः వదంతి స్మ। ఇవం కృత్వాపి కావ్యాని సత్యేన పరమార్థతః కవిత్వ బీజమితి యదస్తి తదస్మాభిర్జ్ఞాయతే వా న వా అస్మాభిः ప్రాప్యతే న వా ఇది జ్ఞాయతే। एवं विद्यमाने अवधानम् इति प्राचीना कला, तस्य पोषणाय तदनन्तरम् आदरणाय सर्वैः भाव्यमिति उक्त्वा गृहकवित्वप्रार्थनानि कानिचन निवेद्य तदनन्तरम् अवधानं साक्षात् भवद्भिः द्रष्टुं शक्यं। किं विश्वस्य हेतुरिति चान्तः सत्त्वमेकं ध्रुवं साक्षीत्या भुवनोदयात् अगणितैः स्वीयैः पृथक् दर्शनैर्नित्यं चिन्तितमस्ति चास्ति मनसा लोके चिरं मानितं तद्दिव्याद्वयचेतनं हृदि सदा विन्दामि सर्वं शिवम्। अवधान विधानधानधन्यां स्तवनीयां सवनायितात्मविद्याम् अविलम्बसरस्वतीं नुयाचे अविलम्बसरस्वतीं नुयाचे अवलम्बे पदपद्धतिप्रसिद्धाम्। नाहं क्रमाप्तघनकोमलदेववाण्यां सद्यो नवद्यकविता रचना प्रबुद्धा पाण्डित्यपाकरहितोऽप्यनधीतचित्तोऽपि साङ्गं काण्डसप्तकात्मकं यजुर्वेदात्मना विद्यते श्रुतिभगवती तस्याः समग्रम् अध्ययनं न कृतं। तदर्थम् अनधीतचित्तोऽपि आसक्तिमात्रसहितोऽपि समागतोऽस्मि। पूर्वसूरीन् अपूर्वश्रीयुतान् काव्यक्रियानये प्रार्थये दाक्षिणात्योऽहम् उत्तरक्षेमकातरः। मध्यभूमिरियं नागपुरी उत्तरक्षेमकातरः। औत्तराः तत्र विद्यन्ते, अहं तु दाक्षिणात्याः उत्तरक्षेमकातरः अस्मि। कातर्यन्तु मम उत्तराणि समीचीनानि भवन्ति वा न वा इति, तदर्थम् उत्तरक्षेमकातरः इति। पृच्छकप्राज्ञपङ्क्तिस्तु मद्यत्नस्योपकारिणी इष्टेषु रसरक्तेषु स्पष्टौत्कृष्ट्यविधायिनी। एतावन्ति प्रार्थनापद्यानि। मम तु रोमाञ्चनमभूत् श्रुत्वा वार्तामिमां। कालिदासस्य मेघदूतस्य स्थले मेघदूतस्य निर्माणपरिसरे मम अवधानं प्रचलति इति। तस्मात् मम अत्यन्तं प्रियः पूजनीयः कविवरः सः। तदर्थं विश्वविद्यालयञ्च मनसि निधाय भवन्तः नागपुरीयाः रसिकाः तानपि हृदि कृत्वा किञ्चित् प्रस्तौमि। चक्रे चक्रे यस्मात् कविकुलगुरु स्वीय संदेशकाव्यं। चक्रे यस्मात् कविकुलगुरु स्वीय संदेशकाव्यं। चक्रे यस्मिन् कविकुलगुरु स्वीय संदेशकाव्यं। गोत्रे तस्मिन्नहमपि गोत्रं नाम पर्वतः, गोत्रं नाम
एकस्मिन् गुरोः सन्निधावेव ये सर्वे पठन्ति तस्यापि सागोत्र्यं भवति इति भवन्तः सर्वे जानन्ति विद्वत्पश्चिमाः धर्मशास्त्रे नदीष्णाः। तस्मात् गोत्रे तस्मिन्नहमपि मुदा गोत्रे तस्मिन्नहमपि मुदा वर्तमानो वधातुं मेघो भूद्यः मेघः अभूत् मेघो भूत्यः सजलज दूतो भूत्यः सजलजलदः दूतो भूत्यः सजलजलदः दूतो भूत्यः सजलजलदः सोद्य मत्पद्यपुञ्जे दूतो भूत्यः सजलजलदः सोद्य मत्पद्यपुञ्जे सिच्यादच्छान् रसमसिच्यादच्छान् मधुरसकणान् सिच्यादच्छान् मधुरसकणान् ऊष्मकारण्यकल्पे कालिदासस्य दूतभूतः मेघः एव अद्य मम काव्ये ग्रीष्मवनसन्निभे नैरस्यदोषम् अपहर्तुं सिच्यात् रसमय मधुकणिका प्रयाणि जलानि इति प्रार्थ्य राष्ट्रस्य भक्तिरिति यः शिवतातिभावः राष्ट्रस्य भक्तिरिति यः शिवतातिभावः राष्ट्रस्य भक्तिरिति यः शिवतातिभावः प्रख्यातिमञ्चति सदा रसतां प्रख्यातिमञ्चति सदा रसतां सनीतः प्रख्यातिमञ्चति सदा रसतां सनीतः वर्णेकरेण विदुषा निजकाव्यकञ्जैः वर्णेकरेण विदुषा निजकाव्यकञ्जैः तस्मै प्रणामशतकं विनिवेदयामि शताब्द्युत्सवेऽस्मिन् प्रणामशतकम् अर्पयामि। भक्तिः रसो वा न वा इति महती चर्चा प्रसरति साहित्यमीमांसा क्षेत्रे। किञ्च राष्ट्रस्य भक्तिरपि भावः रसत्वेन परिपाकमञ्चति इति निश्चप्रचं न्यबोधि परमकविना विदुषा च अत्यन्तं राष्ट्रभक्तिभरितेन वर्णेकरेण कविवरेण। तस्मात् अहं मन्ये आधुनिकेषु संस्कृतसाहित्यसन्दर्भेषु महाकाव्यानि यैर्विरचितानि तेषु प्रथमां पङ्क्तिम् अर्हति शिवराज्योदयं महाकाव्यं। तदर्थमेव पद्येऽस्मिन् शिवताति इति प्रयोगे स एव भावः मयि निक्षिप्तः। इदानीं संख्याबन्धपृच्छकाः कृपया संख्यां दातुम् अर्हन्ति। सर्वेभ्यो नमः। अवधानी महोदय, कृपया। अधुना देशे सर्वत्र या संख्या चर्चायां वर्तते तामेव संख्यां प्रदास्यामि। 370 संख्याबन्धार्थं संख्या भवति 70,300 इति। उदारकल्पः अवश्यं यतिष्ये। भवद्भिः यदा कदापि प्रष्टुं शक्यते। 370। इदानीं निषेधाक्षरपृच्छकैः वस्तु देयं भवति। कृपया वस्तु दीयतां। प्रत्यक्षरं निषिध्यते। यथा अस्माकं सर्वकार्याणि भवन्ति निषेधपूर्वकमेव। नात्र क्रियते किञ्चित्, नात्र किमपि विधीयते, वी डोंट डू दिस, यू डोंट कम टू अस, एवं सुकृतशतफलमिव इदानीं केन्द्रसर्वकारः कृपया तथा एवं रेड् टेपिसं वर्तते खलु, तद् ह्रियमाणं वर्तते।
हरिः ओम् सपृच्छकेभ्यः अवधानिमहोदयेभ्यः एवं सपृच्छकेभ्यः अवधानिभ्यः गणेशवर्येभ्यः नमस्कारः। एवं सभ्येभ्यः विराजमानेभ्यः पुरतः नमः। येषां मुखे स्वयं सरस्वती विलसति तस्याः निषेधः कथं करणीयः इति मम काचन चिन्ता, परन्तु कर्तव्यम् ओढव्यं। किञ्चित् महोदयानां विषये कविताद्वयं लिखितमस्ति, तत् श्रावयित्वा अग्रे अहं मम कर्तव्यं निर्वक्ष्यामि। हाथ में राम राम बगल में लाठी प्रख्यातम आभाणकं जानन्ति एवं स्तुतिपद्य पुरस्सरं ते निषेधं कुर्वन्ति। अष्टावधानं प्रथितं जगत्यां नारङ्गपुर्यां नवतां विधत्ते। अस्माकं कृते नवतां विधत्ते, न तु भवतां कृते। ममापि दृष्टपूर्वा अपि ह्यर्थः काव्ये रसपरिग्रहात् सर्वे नवा इवा भवन्ति मधुमासविवद्रुमाः इत्याह तत्र भवान् आनन्दवर्धनः। तथा प्रत्येकमपि कार्यक्रमः नवताय भवति, नवतार्थं भवति। अष्टावधानं प्रथितं जगत्यां नारङ्गपुर्याम् इत्युक्ते सन्त्रानगरी इति नागपुरस्य प्रसिद्धं नाम। नारङ्गपुर्यां नवतामुपैति एवं शतावधाने प्रचुरं यशोयान् प्राप्तान् गणेशाख्यबुधान् इहोहम् सपृच्छकान् शास्त्रपरायणान् तान् नैकासु भाषासु च वाग्मिनो वै वन्दे कवीन् स्वागतिकः प्रभूतं विनिर्मितान् शिष्यगणान् विनम्रः। तेषां शिष्याः अपि भारते न न न न मम शिष्याः, ते सर्वे मम वैश्याः, मम कलया प्रेरिताः, न कलयापि मया पाठिताः। एतद् भवतां वैशिष्ट्यं। वाग्देवी तनुते तनुं सरसिजा सन्ना स्वकीयां त्वयि विद्या चुञ्चु गणेशसूरिवदने लालस्यते सन्ततं पुंभावं खलु शारदाथ वरदा। शारदा पुंभावं प्राप्ता वर्तते। पुंभावं खलु शारदाथ वरदा प्राप्ता निषेधाक्षरं। शारदा अथ वरदा पुंभावं प्राप्ता वर्तते। इदानीं निषेधाक्षरं दत्वा किं ऋणधानि काव्यरचनां जिह्वाग्रवृत्तिं तव सदा। निषेधाक्षरं दत्वा अहं किं काव्यरचनां तेषां ऋणद्विऋणध्वनि इति आशयः। सम्प्रति प्रकृतम् अनुसरामि। आतङ्कवादेन हि पीडितोतः आतङ्कवादेन हि पीडितोतः सम्प्रार्थये सम्प्रति भारतोऽहम्। अहम् इत्युक्ते भारतदेशः भवतः प्रार्थयते। आतङ्कवादेन हि पीडितोतः सम्प्रार्थये सम्प्रति भारतोऽहम् आनुष्टुभे छन्दसि पद्यमेकम् आनुष्टुभे छन्दसि पद्यमेकं विरच्य मां मोचय कृच्छ्रवृत्तेः। आहा, साधु साधु। आनुष्टुभे छन्दसि आतङ्कवादः इति विषयः। आतङ्कवाद निरासः विषयः। अस्तां प्रथमः निषेधः। एव किम् अक्षरं निषिध्यते भवता? आ इति निषेधः। अकारस्य एव निषेधः। अक्षराणाम् अकारोऽस्मि इति साक्षात् भगवत एव निषेधः। अस्तु, ह्रस्व अकार वा दीर्घ? आकारः। आकारः आकारो निषिध्यते, किन्तु निराकाराः वेदान्तिनो वयममि निराकारेपि तात्पर्यं वयमहि। अवधानिनः कृपया। मैक्स् रामकृष्ण पेजत्ताय महोदयः स्वनामधन्यः संस्कृतकविः, प्रवर्धमानः अष्टावधानी च दैवज्ञः। स तु ग्रहानपि निगृह्णन्तुं समर्थः, एवं ग्रहनिग्रहेपि समर्थः, निग्रहानुग्रहसमर्थः। इदानीम् अवधानी एव अप्रस्तुतप्रसङ्गत्वेन भवति इति मोदाय, महते मोदाय। मैक् टेस्ट् कृतवान् तावदेव। एवं भवति।
एवं भवति विघ्नसन्तोषिणः कथमिति चेत् न किञ्चिदपि कुर्वन्तु केवलं साक्षात् आगमनेन दर्शनेन स्पर्शनेन श्रवणेन वीक्षणेन केनापि लोकोपकारं वा लोकापकारं वा कर्तुं प्रभवन्ति खलु निमित्तमात्रेण ते तोषयन्ति भाययन्ति भीषयन्ति च आम् अकारो निषिध्यते भा आम् भा भा इति तत्रापि आकारः वर्तते तस्मात् दे दे देव एव शरण्यः वकारः एव निषिध्यते शे देशे देवो नास्ति चेत् देशः नास्तिकानामपि परमावश्यकः देशे महोदय आम् तृतीयपङ्क्तौ तृतीयं गृहं मध्यममणिः आम् चतुस्सप्ततिः 74 मध्यमं गृहं 74 थर्ड रो थर्ड कालम 74 निषेधः नास्ति निषेधः नास्ति पदं समाप्तं केन वा हेतुना निषेधः करणीयः इति उदारता प्रदर्श्यते देशे अवधानिनः हा इदानीं तु अस्ति प्रश्नः हा बहूनि अवधानानि दृष्टानि सङ्ख्याबन्धप्रष्टा सङ्ख्यां दद्यादिति पृच्छ्यते निषेधाक्षरी प्रष्टा निषेधं कुर्यादिति पृच्छ्यते भवद्भिरादौ क्वापि अप्रस्तुतप्रसङ्गी प्रश्नान् कर्तुम् अर्हति कुर्यादिति भवद्भिः क्वापि दृष्टं मया कृतं मया न दृष्टं प्रतिभाफलमिव अप्रस्तुतप्रसङ्गिनामपि व्यवहारः अनिषिद्ध एव प्रवर्तते तस्मात् स्वागतं न किञ्चित् अपेक्षितम् इदानीं स्वागतं देवाय इति वदामः न तु असुरेभ्यः अत्र असुराः असून् रान्ति इति असुराः देवपूर्वाः असुरा देवपूर्वाः इति पूजनीयाः अत्र ज्येष्ठाः गरिष्ठाः निषेधः नास्ति देशे भ र इति निषेधः र इति निषेधः रेफनिषेधः क्रियते यं देशे भयं भयं देशे भयं न न इति निषेधः हि च इति निषेधः तं देशे भयं हितं क हा देशे भयं हित ह हितं हा हितं हितं हा ह इति वा हा इति वा हा दीर्घ हा दीर्घ उद्गारः तकारः निषेध्यते भवद्भिः मङ्गलपद्ये हा अच्छादच्छान् मधुरसकणान् ऊष्मकारुण्यकल्पे इति उक्तं प्रातरेव भवद्भिः मधुरसकणाः कुतः प्रार्थिताः इति अत्र मम अपरोपि प्रश्नः वर्तते मधुरसकणाः केवलं भवद्भ्यः एव उत अस्माकमपि तत्र हिस्सा वर्तते सर्वेभ्यः यदि भवद्भिः पद्यरूपेण अप्रस्तुतप्रसङ्गे केचन प्रश्नाः समाद्रियन्ते तर्हि तत्रापि मधुकणानां वितरणं भवति अत्र मधुना तात्पर्यं न प्राचीनभारते विद्यमानानि यानि आसन् आसवानि यथा पैष्टि माध्वी गौडी इत्यादीनि तानि न मधुवातारुतायते मधुक्षरन्ति सिन्धवः इति मधु प्रार्थितं मया माध्वी कृपा प्रार्थिता भगवतः तस्मात् मधुनाम अमृतत्वेन सोमत्वेन जीवपोषकद्रव्यत्वेन ऊर्जाकारकद्रव्यत्वेन प्रार्थितः तकारः निषिद्धः तकारः निषिद्धः तकारः देशे भयं हितं हातुम् इति कर्तुम् आसीत् मनीषा मम सा अपगता लूना अभूत् मम आशावल्ली देशे भयं हितं मनीषा इदानीं नास्ति इदानीं तु दीपिका बिपाशा
अहं चिरन्तनः पुरातनः खलु भवान् नवयौवनशाली वयं तु ओल्ड् इस् गोल्ड् इति मन्महे बद्धि भवद्भिः आसीन् मनीषा इत्युक्तम् पुराणमित्येव न साधु सर्वमिति भवताम् अभिप्सा मनीषिणः भवन्तः इति मत्वा मनीषा इति मया चिन्तिता देशे भयं हितं न्या हान्या पादः पूरितः हितं हान्या देशे भयं हितं हान्या इति पादः समाप्तः देशे भयं हितं हान्याः देशे हितं महोदय प्रथमपङ्क्तौ द्वितीयं गृहं प्रथमपङ्क्तौ द्वितीयं गृहं यदुक्तम् इदानीं या संख्या उक्ता प्रथमतः 74 इति तदधिका एक 75 75 सेकेण्ड् हौस् फस्ट् रो प्रथमपङ्क्तिः द्वितीयं गृहं 75 इदानीं समस्यापूर्णविद्वान् पृच्छकः अत्यन्तं वयसा कनीयान् विद्यया च महीयान् विराजते मम अत्यन्तं गौरवास्पदं मित्रं श्री शशिकिरणः स तु इंजिनियरिङ्ग् परीक्षां कृत्वा तत्र अत्युन्नतरूपेण श्रेणीं च लब्ध्वा संस्कृतसाहित्यमीमांसायां मास्टर्स् अपि स्नातकोत्तरपदवीं च स्वीकृत्य काव्यशास्त्रेषु मग्नः आङ्ग्लभाषया कन्नडभाषया संस्कृतभाषया च सम्यक् लिखति मया सह कविताः अपि प्रणयति एवं सम्भूय समुत्थानं पार्ट्नर्शिप् रूपेण काव्यद्वितयं लिखितं रामानुरागानलं वात्सल्यगोपालकम् इति श्रीरामं श्रीकृष्णं च अधिकृत्य विशिष्टप्रसङ्गौ स्वीकृत्य एवं यौगन्धरम् इति काव्यं तदनन्तरं स च भाषान्तरकार्ये अनुवादकार्ये अपि कोविदः प्रेक्षापत्रिकायाः सम्पादकचतुष्टये अन्यतमः श्री शशिकिरणः समस्यां प्रददाति सर्वेभ्यः नमः इदानीमेव उक्तम् अवधानिवर्यैः सम्भूय किञ्चित् समुत्थीयते इति किन्तु अत्र मया समस्या दीयते सा च समस्या सम्भूय समुत्थाने समस्याः अवश्यं भवन्त्येव पार्ट्नर्शिप् इस् आल्वेस् प्राब्लमेटिक् कुटुम्ब एव तत्र निदर्शनं परमं निदर्शनं यदा पूर्वम् अवधानसभागमनपूर्वं पेजत्ताय महोदयेन सह संवादसन्दर्भे अहिनकुलं काकोलुकीयम् एवं समासविषये चिन्तनं क्रियमाणमासीत् तदा तस्मिन् वर्गे वधूवरम् इत्यपि आगन्तुं शक्यम् इति तैः व्यपदिष्टम् साधु समस्यापङ्क्तिः इयं वर्तते वृष्टिप्रदो जायत राजराजः वृष्टिप्रदो जायत राजराजः राजराजः कुबेरः स तु धनाधिपतिः धनदः वैश्रवणः एकाक्षिपिङ्गलः इत्यादिभिः नामभिः कीर्तितः स तु कथम् इन्द्रस्य स्थानम् आरोढुं शक्नुयात् इति पद्ये समस्या वर्तते वृष्टिप्रदो जायत राजराजः वृष्टिप्रदो जायत राजराजः नागपुरं रागपुरं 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 अभ्यन्तरे विरागपुरमपि जायेत अवधानिनां नाम रा गणेशः इति वर्तते तस्य शार्ट् फार्म् रागशब्दः वर्तते तस्मादहं वदन्नस्मि नागपुरं रागपुरं जातमिदानीं नमामि तद्धेतुम् अनुरागपुरं भूयात् विरागपुरं अनुरागपुरं भूयात् विरागपूर्यमतोपि भवति नु वा किम् छन्दोभाषणं भवन्तः प्रातः पूरीं खादितवन्तः इदानीं विरागपूरी इति पूः पुरम् इति स्त्रीलिङ्गे वर्तते पूरी एव खादिता मया किञ्च वायुपूरिता एर् बबल् इव अवधाने छन्दोभाषणमपि स्यात् इति अत्र भवतां कुलपतिवराणां मनीषा इङ्गितं तस्मात् छन्दोभाषणमपि मध्ये मध्ये प्रचलति यतः ते सिद्धहस्ताः कवयः आशुकवयः अवधानिनः तस्मात् सुकर्मितं कार्यं महोदय
द्वितीया पङ्क्तिः द्वितीया पङ्क्तिः पञ्चमं गृहम् पञ्चमं गृहम् सप्ततिः फिफ्थ हाउस सेकेंड रो सप्ततिः 70 इतः परं त्रीणि आगतानि चेत् 370 भवति। कथञ्चिदपि भवेत् 370 आर्टिकल् सर्वतो भद्रत्वेन भवेत् इत्येव कथञ्चिदपि आयोज्य कथञ्चिदपि आकलय्य पश्यामश्चेत् ऊर्ध्वतः अधस्तात् पार्श्वतः पुरस्तात् एवं लम्बकर्णतः कस्मिंश्चिदपि मार्गे वयं गच्छामश्चेत् तत्र 370 एव भवतु इति आशंस्य एवं कृतमस्ति। तस्मात् सर्वतो भद्रत्वं वर्तते एव अस्य यन्त्रस्य स्थापनेन काश्मीरेषु नितरां शान्तिः सञ्जायते। आम् वृष्टिप्रदो जायत राजराजः वृष्टिप्रदो जायत राजराजः श्री श्रीनिवासस्य विवाहयोगे श्री श्रीनिवासस्य विवाहयोगे प्रथमा पंक्तिः श्री श्रीनिवासस्य विवाहयोगे समस्या पूरिता एव प्रायेण श्री श्रीनिवासस्य विवाहयोगे इदानीं दत्तपदं तत्र विद्यते तरुणः कन्नडभाषायाम् अत्यन्तम् उत्तमः अवधानी श्रीमतां कुलपतिचरणानां शिष्यः अपि आसीत् संस्कृतस्नातकोत्तर अध्ययनसन्दर्भे अयञ्च अहमिव यन्त्रशिल्पे कृतपरिश्रमः प्राप्तपदवीकः एवं शशिकिरणश्च मेकानिकल् इंजिनियर् गणेशभट्टकोप्पलतोटश्च मेकानिकल् इंजिनियर् तस्य स्फूर्तिस्थानेन श्रीमती च समागतः तस्मात् सप्तपदीनं सख्यं यत्र विद्यते तेन प्रेरणेन इदानीं पदचतुष्टयं ददाति दत्तपदविभागे कृपया सर्वेभ्यो अत्यन्तम् उत्तमः कन्नड कविश्च कविर्नाम साम्प्रदायिके मार्गे रमणीयानि काव्यानि निर्मातुं यः प्रभवति तादृशः अभिजातः कविः। सर्वेभ्यः नमस्कारः। अद्य वयं कालिदासस्य समीपे एव स्मः इति भासते अतः कालिदासस्य काव्यात् एव वस्तु उद्धृतं शकुन्तलायाः मनसि किं चिन्तनम् आसीत् इति दुष्यन्तस्य वियोगात् अपरं वियोगानन्तरं किम् आसीत् तस्याः मनसि चिन्तयन्ति यमनन्यमानसा इति दुर्वाससः शापसन्दर्भे का चिन्ता आसीत् मनसि इति पदचतुष्टयं तु अस्माभिः श्रुतं किल प्यार किया तो डरना क्या अतः मया प्यार किया दीर्घमपि स्वीकर्तुं शक्यते किया प्यार किया डर क्या इति पदचतुष्टयं दीयते। प्यार किया डर क्या प्यार किया डर क्या वृत्तं भवता स्वीकर्तुं शक्यते कथं प्यार किया डर क्या न मया कृतं तस्मात् भीतिरपि नास्ति अथवा भीतिरेव अस्ति इति वा शकुन्तलया कृतं खलु भवद्भिः अहं तु शकुन्तलायाः चिन्तनं पृष्टवान् अधुना भवद्भिः किमपि साप्तपदीनं सख्यम् इति किमपि साप्तपदीनाङ्गत्वेन उपफलत्वेन दैन्यमपि भवेत् दीनदीना भवन्ति दूनदूना भवन्ति पाणिग्रहणफलं तत् सर्वमपि फलं सफलं विफलम् अथवा उपफलसहितं च भवेत् एवम् औपफल्येन भवति इति तात्पर्यम्। अप्याराति गीतिः अप्याराति निरोधा अप्याराति प्यार अप्याराति निरोधा दुष्यन्तः तस्याः मनसि निहितः अपि अराति निरोधा पूर्वमेव शकुन्तलया राक्षससंहारः कथं क्रियते अमुना पार्थिवमणिना इति अनुभूतप्राय एव द्वितीयाङ्कान्ते वयं पश्यामः शाकुन्तलनाटके तस्मात् अप्याराति निरोधा इति प्रथमः पादः। इदानीं चित्रकाव्यस्य प्रष्टा विद्यते श्रीमान् वासुकिः मम अन्यः सुहृत् स च संस्कृते अवधानं दत्तवान् द्विवारं तेन अवहितं
स च प्रौढः कविः गम्भीरभावानां प्रकाशकश्च स च हार्ड्वेर् विभागे स्नातकपदवीं च प्राप्य इंजिनियरिंग स्तरे अहमिव स च इन्स्टिट्यूट् आफ् सैन्स् महाविद्यालये पठितवान् स्नातकोत्तरपदवीम् इदानीमपि तस्मिन्नेव क्षेत्रे कार्यं कुरुते गम्भीराध्ययनं तु शशिकिरणस्य वा वासुकिनः वा वासुकेर्वा सर्वेषामपि कुलधनमिव प्रतिभाति इदं सन्तोषस्थानं यद् अस्मद्युवकाः भूयो भूयोपि स्वदेशभक्ताः ज्ञानपूर्वकं स्वदेशनिष्ठा तेषां जागर्ति तदनन्तरं तेषां स्वदेशभक्तिः ज्ञानपुरस्सरं यथा वर्तते तथैव क्रियात्मिका च राराजते एवं विद्यमानः वासुकिः चित्रकाव्यमिति विभागमधिकृत्य किञ्चित् प्रस्तौति चित्रकाव्ये बहवः प्रकाराः भवन्ति वर्णचित्रं स्थानचित्रं बन्धचित्रं गतिचित्रं भाषाचित्रं श्लेषचित्रं गूढचित्रम् इत्यादीनि बहूनि भवन्ति काव्यानि तत्र न जाने किं वा दीयते इति पेण्डोरास् बाक्स् इति कथयन्ति खलु ग्रीक् पौराणिकज्ञाः तथा ऐ डोण्ट् नो वाट् ఈస్ गोयिङ्ग् टु हेपन् टु मी चित्रं विचित्रं भवेत् नमस्ते चित्रकवितायां वधानी महोदयः मेघदूतप्रशस्तिं वा कालिदासप्रशस्तिं कवयतु आदावेव भवता कालिदासस्य विषये प्रसङ्गान्तरेण प्रायः पद्यमुक्तं स च भावः नात्र आगन्तव्यः चित्रकविताविभागीयः पृच्छकः निषेधविभागीयपृच्छकः इव ज्ञातं मया भवता द्विरुक्तिः न कदाचित् भवति इति न जाने तथा कवयः विशिष्य अवधानिनः द्विरुक्तिं वा बहुक्तिं वा सर्वथा आमनन्ति विषयान्तरं वाञ्छसि चेत् प्रावृड्वर्णनं कवयतु मास्तु अत्र कारुण्यमेव मास्तु निष्करुणं भवद्भिः करणीयं प्रस्तावनं मेघदूतप्रशस्तिः मेघदूतविषये कल्पना दारिद्र्यमेव न भवति मेघदूतस्य स्मरणमात्रेण एव कवेः कस्यापि कल्पनोज्जीवनमेव भवति तस्मात् भीतिर्मास्तु अथवा कालिदासप्रशस्तिः अस्तु चित्रकाव्यप्रकारः कस्मिंश्चिदपि बन्धे महोदय पञ्चमपङ्क्तौ प्रथमं गृहं फस्ट हाउस फिफ्थ रो एकोनसप्ततिः 69 अवधानिनः आमाम् अस्माकं आङ्ग्लभाषायां टूत् इति एकवचनं टीत् इति बहुवचनं परन्तु अस्माभिः टूत् पेस्ट् टूत् ब्रश् इत्येव शब्दः प्रयुज्यते टीत् वस्तुतः टीत् पेस्ट् टीत् ब्रश् इति स्यात् तत् सत्यं तत्र वच्मि आङ्ग्लेयाः कथं मन्यन्ते वा न जाने समासः अस्ति इति हेतुना एकवचनमेव बहुत्वेन कल्पितः एकवचनं बहुत्वेन कल्पितं टूत्पेस्ट् इत्यनेन टूत् संज्ञया टीत् अपि अन्तर्हिता भवन्ति इति समासः यथा इदानीं छात्रालयः इति वच्मः एकवचनमेव भवति प्रातिपदिकत्वेन स्वीकुर्मश्चेत् तथा एव अत्रापि इति तस्मात् संस्कृतव्याकरणानुरोधिनी आङ्ग्लभाषा इत्यपि स्थापयितुं शक्यते यद्वा प्रथमः उपयोक्ता एकदन्तः स्याद्वा इति मन्ये किञ्च तस्य जननात् पूर्वमेव माता स्नातुं गता स्नानात् पूर्वं दन्तधावनं ननु तस्मात् पार्वत्या एव प्रायेण पूर्वं गच्छामश्चेत् जननी जनकावेव दन्तधावनकारणौ इति पद्मबन्धेन करिष्ये
कालिदासस्य प्रशस्तिम् अष्टदलपद्मबन्धं करिष्यामि। जयश्री जयश्री यजन जय जय श्री यजन जयश्री यजन स्थान जयश्री यजन स्थान जयश्री यजन स्थान जयश्री यजन स्थान इति दलद्वयं समाप्तम्। इदानीम् आशुकवितायाः पृच्छकाः श्रीमन्तः पेन्ना महोदयाः वस्तु प्रदास्यन्त्विति याचे। सभाये नमः। अद्य सुदिवसः। यद्यपि क्षीणे पुण्ये मर्त्युलोकं विशन्ति इति वदन्ति, तथापि अस्मिन् दिवसे साक्षात् स्वर्गतः वर्णेकर् महोदयाः अत्र शताब्दकार्यक्रमे अत्र समुपायाताः इति पश्यामि। तर्हि वर्णेकर् महोदयाः अस्मिन् सभाप्राङ्गणे एतम् अवधानकार्यक्रमम् इदानीं वीक्षमाणाः सन्ति। एतद् वर्णनं क्रियतां स्वेच्छावृत्ते। अवश्यं करिष्यामि। वर्णेकर महोदयानां काव्यपरिचयः मया जवहरतरङ्गिणी काव्यात् प्राप्तः। तत्र नैकानि रमणीयानि वृत्तानि विहितानि सन्दृब्धानि। तत्तः महोदय, चतुर्थपङ्क्तौ चतुर्थं गृहं। चतुर्थपङ्क्तौ चतुर्थं गृहम्। एकसप्ततिः 71 फोर्थ हाउस फोर्थ रो एकसप्ततिः 71 बहु रमणीयं वस्तु दत्तं। द्रुतविलम्बितपद्यगतिं स्मरन् द्रुतविलम्बितपद्यगतिं स्मरन् द्रुतविलम्बितपद्यगतिं स्वरं निजकृतौ शिवपार्थिवसन्मणेः निजकृतौ शिवपार्थिवसन्मणेः निजकृतौ शिवपार्थिवसन्मणेः निजकृतौ इदमिदं नवदा इदमिदं नवला इदमिदं पार्थिवसन्मणेरिदमपि प्रसरेदिति चिन्तया कविवरो हसतीति निजाप्रमा। वर्णेकर महोदयानां शिवराज्योदयं काव्यं बहुकालात् पूर्वम् आरब्धं। तदनन्तरं कतिपयकालपर्यन्तं स्थगितप्रायमेव आसीत्। तदनन्तरं पुनश्च ते प्रायेण 14 सर्गानन्तरं वा 13 सर्गानन्तरं वा इति सम्यक्तः न स्मरामि, पुनश्च मङ्गलपद्यमेकं विलिख्य आरब्धं। वसन्ततिलकछन्दसि मङ्गलपद्यं विधाय उपजात्या काव्यं पुनश्च अग्रे नीतं। तथा तेषां काव्यं यथा द्रुतरूपेण आरब्धं। तत्र काव्यस्य आरम्भः आदरणीयानां महामहोपाध्यायानां वि मिराशि इत्यादीनां गुरुचरणानां सन्निधावेव सङ्कल्पः कृतः। तदनन्तरं तस्मिन्नेव दिवसे रथोद्धता छन्दसि प्रथमसर्गः यथा कण्ठस्थीकृतः इव पूर्वकण्ठस्थीकृत इव साक्षात् लेखन्या निर्गतः सर्ग एव इति तैः लिखितः प्रस्तावनायां। तदनन्तरं शीघ्रतया काव्यमगात् अग्रे, परन्तु मध्ये स्थगितप्रायम् आसीत्। पुनश्च सः अग्रे प्रगतम् इति अहं शृणोमि, अहं जानामि प्रस्तावनतः। एवमेव अवधानमिदञ्च द्रुतविलम्बितरूपेण गच्छति। निषेधाक्षरसन्दर्भे वा अन्यस्मिन् सन्दर्भे काव्यं विलम्बगतौ गच्छति। तदनन्तरं
कुत्रापि समस्यापूर्णे वा दत्तपदविभागे द्रुतत्वेन गच्छति एवं द्रुतविलम्बितरूपेण मम काव्यमिव अवधानमिदमपि गच्छति इति हसन्मनस्कः सुखी भवति महाकविः अत्र भावरूपेण समागतः इति मत्तात्पर्यम्। इदानीं काव्यवाचनम्। आमां वर्णेकर महोदय, the great poet, he started his epic with maximum zeal, so that the first canto itself was instantaneously completed, and he had to visit Raigad fort, I think. For that, he had to stop that somewhere, and again a few months elapsed, it seems. Later, he reassumed the poem once again. Likewise, in this Avadhanam, Druta Vilambita Rupena, at some places it will be slow, and at some other places its pace will be faster, like that it will be going. So is the meter Druta Vilambitam, the meter which I have chosen. And I remember in Jawahar Tarangini, when the poet is making pun about the word Neharu, and all that, he uses Rathodata, and in some other places he uses Druta Vilambitam. Like that, while using his choice of meters, Druta Vilambitam is also a very intimate meter to him. Like that, in the nature of meter, in tune with the nature of the meter, his work Shivaraj Jyotikam, the wonderful epic of modern times, it got completed. So is this Avadhanam going on. Like that, you will be thinking. The topic which was given is, how would the feeling of Varnekarji when he is here, emotionally when he is here, spiritually when he is here, how would be his feelings? That I thought, like his epic poem, even this Avadhanam would go with a slower and faster pace gradually. That was my import. Now, Kavya Vachanam. त्वामालिख्य प्रणयकुपितां धातुरागै शिलायाम् आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम् आश्रयिस्तावन्मुहुरुपचितैः दृष्टिरालुप्यते मे क्रूरस्तस्मिन्नपि न सहते सङ्गमं नौ कृतान्तः सङ्गमं नौ कृतान्तः सङ्गमं नौ कृतान्तः मंदाक्रांता महित विधिना मंदाक्रांता महित विधिना कालिदास कवीनः मंदाक्रांता महित विधिना कालिदास कवीन्द्रक चक्रे काव्यं जलदनिचयाभ्यर्थनेन प्रपन्नं जलदनिचयाभ्यर्थनेन प्रपन्नं तस्मिन् यक्षो लिखति दयिता चित्रं तस्मिन् यक्षो लिखति दयिता चित्रमत्यन्तरम्यम् अत्यन्तरम्यम् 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 कृत्वाप्यास्ते सजलनयनः कृत्वाप्यास्ते सजलनयनो विप्रलम्भाहतोऽसौ
कृत्वाप्यास्ते सजलनयनो विप्रलम्भादृतोऽसौ. कालिदासस्य मेघदूते उत्तरमेघभागे तेन पद्यमिदं निबद्धं. ह्यः अपि कालिदासस्य स्मारकं दर्शम् अस्माभिः पद्यमिदं च साक्षात्कृतम्. एवं योगायोगरूपेण काकतालीयन्यायेन मत्पात्रे इदं पद्यरत्नं पतितं समापतितं च बहुरमणीयतया भगिन्या गीतम् अत्यन्तं श्रवणाभिरामम् आसीत्. तस्मात् तेनैव रागेण तवास्मिन् पद्यरागेण आक्रान्तमनसा मया सहसा पूरि पद्यञ्च कवेः. अत्र आङ्ग्लभाषया व्याख्यातुं यदि अनुमतिर्दीयते सर्वेभ्यः सौकर्याय भूयात् इति. The great poet Kalidasa in his masterpiece Meghadutam, which was composed perhaps on the slopes of Ramagiri, Yaksha is in pangs of separation. He paints his beloved's painting by using the locally available materials. Dhatu Mula means from cinnabar and other materials he sketches. And he wants to comfort her because he thinks that she is angry with him. She is like a Khandita Nayika who is offended. That's why he wants to fall at her feet. But alas, unfortunately, while writing the painting, while preparing the painting, because of the pangs of separation, his eyes are swollen with tears, swelling with, brimming with tears. Swollen eyes are brimming with tears. And he is unable to control, and he couldn't even see the painting. And he curses the bad fate, wicked fate. Even that cursed fate is not allowing me to fall at your feet and look at your beautiful painting because of this separation, because of this pain. In that way, a poet who could respectfully and who could soulfully herald the beauty of marital love, nothing like it. And here we find the greatness of Kalidasa. Everyone can love. But even after having married, if they can love their own consorts, their own better halves, nothing like it. That's why Bhavabhuti says, he's also from very close to these places. He says, Advaitam Sukhatukkayor Anugatam Sarvas Vavastasu Yad Vishramo Hridayasya Yatra Jarasa Yasmin Naharyo Rasaha Kale Navaranatyaye Pranate Yat Premasaram Sthitam Bhadram Tasya Sumanushasya Kathamapyekam Hi Tat Prapyate Sukhatukkayoho Advaitattvena Yad Bhavyam Dampatyam Tadeva Paramottamam Iti. Samagre Raghumshepi Evameva Dampatya Yogaha Dampatya Yagascha Mahakavina Anena Pratyapade Tasmad Avashyam Asmabhi Hridi Kartavyam Tu दाम्पत्य प्रणय एव अत्यंतम उत्तमः. अनेनैव कारणेन शाकुन्तलं तेन व्यर्चि. सर्वोच्च रूपेण परस्पर तपस्संपत् फलायित परस्परौ प्रपंच माता पितरौ प्राञ्चौ जायापति स्तुमः इति यद् अप्पय्य दीक्षितैः अभाणि तत् पार्वती परमेश्वर्योः दाम्पत्य गेयं लिखितं तेन कुमारसंभवरूपेण. कलाभ्यां निजतपः कलाभ्यां भक्तानां प्रकटितफलाभ्यां भवतु मे इति शङ्करभगवत्पादैरपि शिवानन्दलहर्याम् आदावेव निजतपः फलाभ्यां परस्पर तपस्संपत्फलौ तौ आदिदम्पती इति. तत्र दम्पती इति वक्तव्यं वा दम्पती इति वक्तव्यं वा इति सन्देहः नीलकण्ठदीक्षितस्य. वन्दे वाञ्छितलाभाय कर्म किं तन्न कथ्यते उत अहं दम्पतिं ब्रूयाम् अथवा दम्पतीः इति. सा वदति बहवः सन्ति तेषां बहवः भवन्ति देवाः बह्व्यः भवन्ति देवताः परन्तु नास्माकं देवताद्वितयमपि विद्यते अर्धदेवतम् एव विद्यते अर्धनारीश्वरत्वेन शिवः अर्धमात्रम् एव इति. तथा एवं भारतीयपरम्परायाः दाम्पत्यधर्मः अत्यन्तम् उत्तमः इति. अत्र ये वर्तन्ते आन्ध्रदेशीयाः ते प्रायेण जानीयुः. पेन्नामहोदय इव विश्वनाथ सत्यनारायणः इव महान् कविः अभिजातकविः आसीत्. ज्ञानपीठप्रशस्त्या पुरस्कृतः. स च बृहत्तरे उपन्यासे नावल् 1000 पेजस् नावल् 1000 पडगलु एकस्मिन् मासावधावेव तेन उक्तलेखनरूपेण समग्र उपन्यासः तेन लिखितः. तत्र सा लिखति पतिपत्नी इति पतिः पत्नी च एवं द्वितयं भवति मिथुनं भवति. When the Indian culture is 1000-fooded serpent-like wonderful culture, it is being reduced to 2 foods. आदिशेषस्य फणामण्डले केवलं फणाद्वितयं वर्तते. तथा आसीत् पतिपत्नी. अनेनैव अलं. Just it is enough. If marital status
and the family is made intact, nothing like it, everything will be rejuvenated because of that. Evam sarve bhavaha kalidasiyaha. That's why great scholar Raghavan says, in him we find most dependable and beautiful message of Indian culture iti. Tatha Kalidasasya kavyam shravanabhiramam anaya bhaginya nyavedi. Idanim dvitiyam avartam gacchamaha. Nishedakshare deshe bhayam hitam hanya deshe bhayam hitam hanya. Idanim agre gacchamaha. अकार हितं हान्या. अवधानिनः दाम्पत्यविषये भवद्भिः उच्यते स्म परस्त्रीमुखं न द्रष्टव्यमिति अस्माकं नियमः, परन्तु श्रुतौ सुमङ्गलीरियं वधूरिमां समे तपश्यता सुमङ्गलीरियं वधूरिमां समे तपश्यता सर्वे सम्मील्य इमां वधूं पश्यता. अमम् अवश्यं पश्यामः, वयं पश्यामः. अस्माकं भारतीयपरम्परा तावत् घोषा इत्यादिकं न आद्रियते. तदर्थं प्रसन्नेन दृगब्जेन पश्यन्तु भवन्तः इमां वधू या वर्तते वधूर्यं पश्यताम् इति तात्पर्यं. दर्शने नास्ति दोषः, किञ्च स्पर्शने दोषः. तस्मादेव निशाम्य निशम्य इत्यादि पदप्रयोगः न कृतः, सन्दिग्धः पदप्रयोगः इति. पश्यत इत्येवं निश्चयरूपेण दूरेणेव द्रष्टुं शक्यम् इति. अकारो निषिध्यते. देशे भयं हितं हान्या. अवधानिन् धी अवधानि महोदय, द्वितीयपङ्क्तौ प्रथमं गृहं द्वितीयञ्च. प्रथमं द्वितीयं. प्रथमपङ्क्तौ द्वितीयं गृहं यदस्ति तत्र या संख्या दत्ता सैव संख्या एकाधिका द्वितीयपङ्क्तौ प्रथमे गृहे, तदधिका एका संख्या द्वितीये गृहे. नाम किं जातं? द्वितीयपङ्क्तौ प्रथमे गृहे षट्सप्ततिः. आम्. द्वितीये गृहे सप्तसप्ततिः. एवम्. अग्रे अग्रे कः वर्णः दत्तः? धी इति. वकार. देशे भयं हितं हान्या. किं वामं करमुन्नमय्य सततं वामं करमुन्नमय्य सततं देदीयते देदीयते. न पूर्णं न जातं मम. किं वामं करमुन्नमय्य सततं वक्षिस्वकं स्वं वक्षिपद्यं समम्. किं वामं करमुन्नमय्य सततं सव्येणापि करेण सन्ततमहं दातुं प्रभुः सर्वथा. सव्येणापि सव्य शब्दस्य वेदाव्युपदेशः. देशे वामं पक्षमुपाश्रितः किमु. वामः पक्ष उपाश्रितो नयम न लेफ्टिस्ट मया नहि मया वामैव सम्प्रार्थिता. वामा एव सम्प्रार्थिता. भगवती शारदा वामतः एव विद्यते, तस्मात् वामैव सम्प्रार्थिता. वामा शब्दस्य सुन्दरमित्यपि अर्थः वर्तते, तस्मात् सरस्वती वामतः एव वर्तते. देशे हितं भयं हितं हान्या. धी हितं हान्या. र धीरा धीरा. यकारः यकारः.
देशे भयं हितं हान्या पा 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 तकार यं धीरापायं देशे हितं देशे भयं हितं हान्या धीरापायं ब्रह्माचार्यविधिः किमत्र गलितः वामैव सम्प्रार्थिता इति वामां सम्प्रार्थयमानाः सन्ति भवन्तस्तु ब्रह्मचारिणः इति अस्माभिः श्रूयते अतः वामार्धेण विराजते भगवती यस्यास्तु मे वन्दनं वामार्धेण जानी वामार्धेन विराजते दयिता तस्य प्रार्थनं करोमि तस्मात् वामतः एव भवितव्यं तदपि वामार्धजानि शिवः देशे भयं हितं हान्या धीरापायं यम् उक्तम् अग्रे मकार देशे भयं हितं हान्या चतुर्थपङ्क्तौ द्वितीयं गृहम् चतुर्थपङ्क्तौ द्वितीयं गृहं चतुर्थपङ्क्तौ इदानीं चतुर्थं गृहं दत्तं पूर्वमेव चतुर्थपङ्क्तौ चतुर्थं गृहं दत्तम् इदानीं द्वितीयं गृहम् षट्षष्टिः 66 सेकेंड हाउस फोर्थ रो निषेधः मकारः मकारः ह ह रेफा देशे भयं हितं हान्या धीरापायम् अवधानिनः श्वः पत्रिकायां रिपोर्ट् प्रेषणीयं वर्तते इदानीम् अवधानिनः पृच्छकाः प्रश्नं कुर्वन्ति अवधानिनः उत्तरं कुर्वन्ति एवञ्च श्वः रिपोर्ट् लेखनावसरे अवधानिनः समकालम् अष्टानां पृच्छकानाम् उत्तरक्रियां कृतवन्तः इति वाक्यं समीचीनमस्ति वा इति किञ्चित् लोकोत्तरक्रिया पत्रकारितायाः इति वच्मि भवितुमर्हति एवमेव भाषाविग्लापकाः भवन्ति सर्वथा किं कुर्मः एवं परिस्थितिरागता ईदृशी खलु बहूनां विश्वविद्यालयानां च अवस्था सञ्जाता तत्र संस्कृतज्ञानराहित्यमेव हेतुरिति मन्ये हतं हर इति न भवेत् एवं क्रियापदं वा नामपदं विचिन्त्य तैः रेफनिषेधः कृतः देशे भयं हितं हान्या धीरापायं प्रथमा पङ्क्तिः पञ्चमं गृहम् पंचमं गृहम् एकोनाशीतिः 79 फर्स्ट रो फिफ्थ हाउस एकोनाशीतिः धीरापायं रेफः निषिद्धः सन् हसन् एकस्य आतङ्कवादिनः नाम हसन् अली इति अलयः सर्वथा हसन्ति पुष्पाणिं लायन्ते किं कुर्मः लायन्ति किं कुर्मः पुनः सकारः सकारः धीरापायं हसन् अवधानिनः ज इदानीं नास्ति ज ज ज जकारः वकारः य हसन् जय
पूर्वार्धः समाप्तः। देशे भयं हितं हानिः इति या विद्यते पातकिनी तया भयं देशे हितं न्यस्तं धीरापायं धीराणाम् अपायकरं भयमेव न्यस्तं। यदि धीराः देशे एवं भयशबलिताः भवन्ति भयाक्रान्ताः भवन्ति तर्हि किं करणीयं? धीरैः न भेतव्यं। तथापि धीराः बिभ्यति चेत् किं कुर्मः? तस्मात् देशे यद् भयं न्यस्तम् आहितम् एवं हान्या धीरापायं तत् हसन् जया इति। कः हसन् जयति इति उत्तरेण उत्तरार्धेन ज्ञातुं शक्यं। तत्र जकारेण यदा मया उक्तं पदं यकारः यदा न निषिद्धः तदा जय इति उक्तं, नो चेत् जजा इति वदामि स्म। विरलप्रचुरं क्रियापदं जजति इति नाम ध्वंसनं कुरुते कुट्टनं कुरुते कुट्टति इत्येवं तात्पर्येण तथा भवति। इदानीं द्वितीया पङ्क्तिः समस्यायाः श्रीश्रीनिवासस्य विवाहयोगे इति श्रीश्रीनिवासस्य विवाहयोगे श्रीश्रीनिवासस्य मया किञ्चित् अद्भुतं संशोधनं कृतमस्ति। भवन्तः अनेकेषां मार्गदर्शकाः संशोधकानाम्। एवमेवं श्रीरामः प्रतिदिनं स्नानं न करोति स्म। स्यात् कथमिव तत्र प्रमाणं यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु जनकतनया इत्युक्तं कालिदासेन। तत्र रामं व्यावर्तयति कालिदासः। रामः मज्जति स्म न तु स्नाति स्म इति तात्पर्यं। वनवासव्रती निमज्जनं कुर्यात् इति शास्त्रं, न तु स्नानं कुर्यात्, स्नानं भोगाय। तस्मात् चेत् शिवतत्वरत्नाकरे मानसोल्लासे एवं विश्वकोशेषु नैके भोगाः निरूपिताः। स्नानभोगः, अनुलेपनभोगः, माल्यभोगः एवं नैके भोगाः 16 भोगाः भवन्ति इत्यपि शास्त्रकाराः कथयन्ति। तत्र स्नानम् अपि एकः भोगः इति मत्वा कविना धीमता विदुषा अपूर्वप्रतिभया समायुक्तेन कालिदासेन एवं अग्रिमजनाः पृच्छन्ति इति मत्वैव श्रीरामः न स्नाति परन्तु मज्जति इति। ब्रह्मचारी दण्डवत् प्लवेत् इति धर्मशास्त्रं वर्तते, न तु जलक्रीडां कुर्यात् इति। ब्रह्मचारिणो एवं ब्रह्मचारिणे एवं विधिनिषेधाः वर्तन्ते, तथा वानप्रस्थस्यापि भवति। रामः वानप्रस्थः न तु सीता, तस्मादेव सालङ्कृता एव समागता। रामायणे तत्र तात्पर्यं विद्यते। लक्ष्मणस्यापि न तथा विधिर्वर्तते, तस्मात् रामलक्ष्मणौ एवं भिन्नावेव स्तौ, किञ्च सीता एव स्नाति स्म। मम शोधपत्रे भवतामपि नाम उल्लेखं करिष्ये। क्वातरूपेण मास्तु सहलेखकत्वेन लिप्तो भवति लेखकः इति वर्तते खलु। श्रीश्रीनिवासस्य विवाहयोगे श्रीश्रीनिवासस्य विवाहयोगे विवाहयोगे अवधानिनः पञ्चमपङ्क्तौ चतुर्थे गृहे का संख्या स्यात्? पञ्चम्यां पङ्क्तौ चतुर्थं गृहं पेनल्टिमेट्। पञ्चमपङ्क्तौ चतुर्थं गृहं। पञ्चमपङ्क्तौ प्रथमगृहं दत्तं न वदामि। न वदतु। 69 69 370 73 5th row 4th house। पञ्चमगृहमपि कथयतु। पञ्चमगृहं पञ्चमपङ्क्तौ 63 पञ्चमपङ्क्तौ पञ्चमं गृहम् अन्तिमं गृहम्। एवं गृहात् गृहात् गमनं भाटकजीविनाम् अस्मदीयानां भाग्यायत्तमेव। श्रीश्रीनिवासस्य विवाहयोगे श्रीश्रीनिवासस्य विवाहयोगे विवाहयोगे लड्डुकं पायसं किञ्चित् आनयन्तु विवाहयोगे। श्रीश्रीनिवासस्य विवाहयोगे रसमलाई अपि
धनव्ययं भूरि विचिन्त्य धनव्ययं भूरि विचिन्त्य धनव्ययं भूरि विचिन्त्य धनव्ययं भूरि विचिन्त्य धीमान् धनव्ययं भूरि विचिन्त्य धीमान् श्री श्रीनिवास स्वविवाह योगे इति कुर्मः श्री श्रीनिवास स्वविवाह योगे धनव्ययं भूरि विचिन्त्य धीरः धनव्ययं भूरि विचिन्त्य धीरः विचिन्त्य धीरः इदानीं दत्तपदे प्यार किया आगन्तव्यं क्रियापदम् अप्यारातिनिरोधा इति प्रथमः पादः प्रदत्तः अप्यारातिनिरोध किया अवधानिनः अपरं किञ्चित् काचित् जिज्ञासा वर्तते एतत् शौचालयस्य रेस्ट् रूम् इति नाम तत्रैव विश्रान्तिः पूर्वं तावत् साहित्यं सर्वविद्याविश्रामस्थानम् इति आसीत् चित्तविश्रान्तये रसानन्दः इति इदानीं तत्र एव विरसानन्दो वा नीरसानन्दो वा रसापकरणानन्दो वा इति तत्रैव न क्वापि लभ्यते हन्त विधिना तत्रापि वाट्सप् द्वारा ईमेल् द्वारा सेल्फोन् द्वारा विश्रान्तिर्न लभ्यते अविश्रान्ताः जनाः तत्रैव महाकाव्यान्यपि समुद्धृतानि भवन्ति निर्मीयन्ते नैकानि काव्यानि नैके कोलाहलाश्च निर्मीयन्ते विरच्यन्ते तदा किया अप्यारातिनिरोधा स्मरति अप्यारातिनिरोधा स्मरति सखा स्मरति सखा स्मरति सखा स्मरति सखा नाकी स्मरति सखा नाकी यान स्मरति सखा नाकियान स्मरति सखा नाकियान सहगन्त स्मरति सखा नाकियान सहगन्त स्मरति सखा नाकियान सहगन्त अप्यारातिनिरोधा स्मरति सखा नाकियान सहगन्त नाकियान नाकिनां याने सहगन्ता यः वर्तते इन्द्रस्य सारथी मातलिः तादृशैः प्रचेतृभिः चोद्यमानेषु रथेषु विहर्तुं प्रभवति यः तादृशः मां स्मरति वा अप्यारातिनिरोधा स्मरति वा स्मरति सखा नाकियान सहगन्ता इदानीं चित्रकवितायाः द्वितीयं चरणं वच्मि तत्र जिज्ञासा पूर्णा न परिहृता मम भवद्भिः तत्र शौचालये काव्यानि निर्मीयन्ते इति न मया लोकैः भवद्भिः उक्तम् इत्यत्र अन्वयः मया तु कविना लोको व्याख्यायते एवमेवं लोको विलोक्य व्याख्यातव्यमिति न अनुभूयैव व्याख्यातव्यमिति न भवद्भिः काव्यानि शौचालये निर्मीयन्ते इत्युक्तं न शौचालये काव्यानि निर्मीयन्ते इति मया उक्तम् एवं तर्हि तर्हि शौचालयस्य सर्गालयः इति नाम कर्तुं शक्यते विसर्गालयः यत्र विसर्गालयो विद्यते यः खलु विसर्गालयः विसर्ग एव सर्गः विद्यते प्रथमः सर्गः सृज विसर्ग इत्येव धातुः अवश्यं तदर्थमेव विसर्गसर्गे सर्गः तस्मादेव तत्र प्रलयोपि भवति जयश्रीयजनस्थान इति उक्तं खलु जयश्रीयजनस्थान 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 जनमान जनमान जय जनमान जये जनमान जये नये जनमान जये नये जनमान जये नये जनमान जये नये जयश्री यजनस्थान
जनमानजये नये। इदानीम् आशुकविता। श्रीमन्तः भवतां काव्यवेगं श्रुत्वा एवं भाति यज्जिह्वाग्रमधिष्ठिता सा सरस्वती अत्यन्तं परवशा भूत्वा नर्नर्ति मोमुद्यते इति भाति अद्य सभायाम्। अत्र मम वर्णनविषयः कश्चन चार्वाकः आजीवनम् ईश्वरेण विश्वसितवान्, परन्तु मरणसमये अकस्मात् सः ईश्वरः अस्ति इति विश्वसितवान्। तर्हि तस्य मानसिकी स्थितिः कीदृशी भवेदिति वर्ण्यताम्। आहा, आस्तिकस्य नास्तिकी भवनस्थितौ मानसी स्थितिः नास्तिकस्य आस्तिकी भवनस्थितौ मानसी गतिः कीदृशी भवति इति उदारः प्रसङ्गः। अवधानिनः कृपया प्रथमपङ्क्तौ तृतीयं गृहम्। 67 67 करुणावरुणालयो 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 करुणावरुणालय करुणावरुणालयः प्रभुः करुणावरुणालयः प्रभुः करुणावरुणालयः प्रभुः परिपातीति विचिन्त्य नास्तिकः करुणावरुणालयः प्रभुः परिपातीति विचिन्त्य नास्तिकः परिपातीति विचिन्त्य नास्तिकः शरणागतिमेव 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 लम्भते शरणागतिमेव लम्भते शरणागतिमेव लम्भते शरणागतिमेव लम्भते सुरवैरिप्रकरो निदर्शनं सुरवैरिप्रकरो निदर्शनं। तत्र परमात्मा करुणालयः इति निश्चित्य सः निश्चिन्तः भवति। कस्मात् असुराणामपि करुणावरुणालयः सः परमात्मा शरणागतिं स्वीकृतवद्भ्यः असुरेभ्यः मोक्षञ्च प्रायच्छत् इति मत्वा सः निश्चिन्तः भवति। तस्मादेव भारतीयसंस्कृतौ आत्यन्तिकं दौष्ट्यम् आत्यन्तिकं इति यत्किञ्चिदपि नास्ति। एटर्नल् ईविल् इति कथयन्ति खलु। वी नेवर् हैड द कान्सेप्ट ऑफ एटर्नल ईविल and we don't even have today, but only in the Semitic religions we have eternal evil. That's why our God, our Paramatma, we should not even say God, our Paramatma Deva is always compassionate, and that's happened true in the case of Ravana or Kumbhakarna or Hiranyakashipu, Hiranyaksha. Anyway, आत्यन्तिक शरणागति विद्यते एव। जयविजयोः कथा एव प्रसिद्धा पुराणेषु। द्वेषेणापि भगवन्तम् आराध्य ते प्राप्तमोक्षाः एवं वर्तते। तस्मात् वियोगिनि छन्दसि निबद्धमिदं पद्यं कारुण्यस्य कारुण्यव्यञ्जिका एषा गतिः। तस्मादेव शरणागतप्रजानां रक्षणायैव भगवान् भवति, राक्षसोऽपि भवतु। यथा रामायणेषु प्रसिद्धः श्लोकः यदि वा रावणस्वयम् इति कथयति, न केवलं विभीषणः शरणागतः यदि अहं त्रातुं प्रभवामि सकृदेव प्रपन्नाय तवास्मीत च याचते अभयं सर्वभूतेभ्यो ददाम्येतद् व्रतं मम इति रामस्य, अपि वा रावणस्वयम् इति। तथा अन्ते मरणान्तानि वैराणि निवृत्तं न प्रयोजनं करितामस्य संस्कारः तवाप्येष यथा मम इत्यपि युद्धकाण्डे तथैव मनुते। तस्मात् नास्तिकोऽपि एवं विचिन्तयति। परमार्थतः अस्मासु नास्तिकास्तिकयोर्मध्ये आत्यन्तिकविवादो नास्ति। अनेनैव हेतुना दर्शनकाराः ये भवन्ति, हरिभद्रसूरिर्वा भवतु षड्दर्शनसमुच्चये, अथवा सायणमाधवोऽपि भवतु सर्वदर्शनसङ्ग्रहे, चार्वाकदर्शनादारभ्य वेदान्तपर्यन्तं सर्वाणि दर्शनानि व्याख्याय समग्रताम् आनयन्ति। कस्मात् कौटिल्यस्य अर्थशास्त्रेपि एवमेव विद्यते। राजा मूर्धाभिषिक्तः नास्तिकान् सर्वान् अपि अनुगृह्णाति इति। एवं क्रियमाणे सति भेदः सापेक्ष एव इति। नास्तिको वेदनिन्दकः इति। वेदबाह्याः अपि भवन्ति जैनाः बौद्धाः, ते अपि परमार्थत्वेन दार्शनिकाः एव इति।
भट्टपादाः कुमारिलाश्च एवमेव मन्यन्ते श्लोकवार्तिके एवं वर्तते शास्त्रान्तरेषु। इदानीं काव्यवाचनं। रम्याणि वीक्ष मधुराश्च निशम्य शब्दान् रम्याणि वीक्ष मधुराश्च निशम्य शब्दान् पर्यत्सुखी भवति यत्सुखितोऽपि जन्तुः तच्चेतसा स्मरति नूनमबोधपूर्वं भावस्थिराणि जननान्तरसोरुदानि भावस्थिराणि जननान्तरसोरुदानि। शाकुन्तले किल शाकुन्तले कविवरः किल पञ्चमाङ्के शाकुन्तले कविवरः किल पञ्चमाङ्के शुश्राव शाकुन्तले कविवरः किल पञ्चमाङ्के दुष्यन्तचेतसि गतं किल हंस दुष्यन्तचेतसि गतं दुष्यन्तचेतसि गतं दुष्यन्तचेतसि गतं ननु हंसपद्याः दुष्यन्तचेतसि गतं ननु हंसपद्याः गीतं विधास्यति मुदा गीतं विधास्यति मुदा रससूत्रसार व्याख्यानभूतममलं चिदुदारभङ्ग्या चिदुदारभङ्ग्या। शाकुन्तलस्य पञ्चमाङ्कगतं प्रायेण द्वितीयमिदं पद्यमिति मन्ये। प्रथमं हंसपतिकायाः गीतं तदनन्तरं द्वितीयं पद्यमिदं। I will explain it in English for the benefit of many people who may not be knowing Sanskrit. Those who know Sanskrit would certainly be enjoying this verse, as they would have already read the whole play and even be enjoying this verse. Ramyani Viksha Madhurascha Nishamya Shabdan. Very well known poem. It reveals the secret of Rasasutra. It's the key to Rasasutra, as Abhinav Gupta opines in his Abhinava Bharati while commenting on the 6th chapter of Natyashastra. There, the simple import is, when we enjoy beautiful music, Ramyani Vikshya, Madhurascha Nishamya Shabdan, when we behold beautiful objects, paintings, or sculptures, or dance, or theatre, or whatsoever, many of our enjoyments come through these two sensory organs, ears and eyes. They are distant perceptive sensory organs. So, that enjoyment needs a psychic distance, rasadura sadharanikaranam bhattanayakasya vapadeshaha. So, it is that when having enjoyed that, our mind becomes melancholic. Paryutsukattvasya Anglabhashayaha nikatanuvarti anuvadaha melancholy iti manye. Melancholy madhura vedana iti kathayitum api shakyam. Paryutsuki bhavati sukitopi chantu, we do enjoy, but that enjoyment is not like getting a reward or getting a hike or getting a promotion or even getting the good news of being divorced. Like that, so many lokanandas are there, but that is not. It's alaukikananda, lokottarananda.
Why it happens? Paryutsukhi bhavati yat sukhitopi jantu. In spite of that joy, we will be having certain amount of melancholy. Why? Tachetasa smrati nunam abhodha purvam bhavastirani jananantara sauhridani. That soul will be remembering so many beautiful associations of past lives. Janma janmantara vasana. Here, the poet has made a very cryptic statement. It's very difficult to understand. I will leave at this instance itself, but I'll just give an anecdote. When the great poet Rabindranath Tagore had come to Bangalore, he delivered a talk on Shakuntalam, General Shakuntalam, in the premises of Central College, the well-known educational institution of Bangalore. Then one scholar by name Nam Shivaram Shastri, a Sanskrit professor of Mysore University, at the end of an hour talk, he requests the poet, what do you say about Ramyani Vikshya Bhagavan Shami Shabdan? For that one verse, the great poet seer Rabindranath Tagore gave a talk itself which extended for another hour. So, Mahakavinam api vyakyanartam bahu kashtam bhavati, bahu vishtancha bhavati padyamidam. Mayapi lekhanadvayam likitam. Asmin vishaye. Tathapi vighatitam va rahasyamidam bahu kashtam vaktum. Tata अस्माकं हृदये याः विद्यन्ते वासनाः तासामेव आस्वादः यदि तटस्थरूपेण क्रियते तदा रसानन्दः सञ्जायते इति स्थायिभावानामेव निस्वार्थरूपेण आस्वादः यदि क्रियते तदा रसः सञ्जायते रसोद्रिक्तता भवति सत्त्वोद्रेकः इति अस्मदालङ्कारिकाः कथयन्ति विश्वनाथादयः एवं स्वस्वरूपानुसन्धानं अन्येन साधनेन यदा भवति तदा रसानन्दः साधनान्तरेण विना यदि सिद्ध्यति तर्हि ब्रह्मानन्द एव इति ब्रह्मानन्दः निर्निमित्तः किञ्च रसानन्दः सनिमित्तः तस्मादेव रसानन्दः ब्रह्मास्वादसहोदरः किञ्च ब्रह्मानन्दः स्वात्मानन्दः अनिमित्तकः अनावृत्तिशब्दात् इति यदभ्यदायि भगवान् बादरायणेन तत्र एकः यदा प्राप्त ब्रह्मानन्दः पुनश्च न निवर्तते तद्धाम परमं मम इति यद्गत्वा न निवर्तन्ते तद्धाम परमं मम इति गीतासु भगवता गीताचार्येण श्रीकृष्णेन यद् अभ्यदायि तत्रापि एवमेव अनुसन्धेयम् इति तृतीयम् आवर्तं पश्यामः समयाभावहेतुना इतोपि व्याख्यातुं न पारयामि क्षन्तव्यम्